ओम श्री गणेशाय नमः। श्री सूर्य हृदय स्तोत्र अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मंत्रैस्तु विविधे सौरै ऋग्यजुः साम संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्धनाप्तेनैव मन्त्रतः खद्योताय च शान्ताय कारणत्रय हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोस्तुते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः काले थ मध्याह्ने नमस्कुर्याद् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं सर्वपापप्रशमनं वेदसार समुद्भवं ब्राह्मणानां हितं पुण्य मृषिसंघैर्निषेवितं अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लांबरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्री सूर्यस्तोत्र ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवांछा श्रियः प्राप्नोति नित्यशः
शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेध सहस्राणि वाजपेय शतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परम दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात् अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवेः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोस्तुते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्रीसूर्यस्तोत्रम् ॐ सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं
त्वां सूर्यं प्रणमाम्यहम्। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेध सहस्राणि वाजपेय शतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परम दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवे। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिवा जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पोतात्मा
शुक्लांबरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्रीसूर्यस्तोत्र। ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धोकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा कर्णांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवेः। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तुते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं
जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्री सूर्यस्तोत्र। ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा कर्णांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेध सहस्राणि वाजपेयशतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात् अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय
नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तुते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां। नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं। प्रातः काले मध्याह्ने नमस्कुर्याद् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं। सर्वपापप्रशमनं वेदसार समुद्भवं। ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसम्। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्रीसूर्यस्तोत्र। ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं। श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम्। एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं। सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम्। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट्। परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहम्। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं। तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च। सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं। गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं। जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं। धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत्। यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च। सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेध सहस्राणि वाजपेय शतानि च। कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परम दाने पितॄणां च समुद्धरं। दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च। केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः। दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवे। उपस्थाय महायोगं देवदेवं दिवाकरं। कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते गृणिने तुभ्यं
सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृत भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः श्रीसूर्यस्तोत्रम् ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात् अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा
पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवेः। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं। नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तुते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां। नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितं। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्रीसूर्यस्तोत्रम्। ॐ सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं। श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम्। एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं। सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट्। परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं। तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च। सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं। गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं। जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं।
धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेध सहस्राणि वाजपेयशतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परम दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवे। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं। नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तुते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं। प्रातः काले मध्याह्ने नमस्कुर्याद् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं। सर्वपापप्रशमनं वेदसार समुद्भवं। ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्रीसूर्यस्तोत्रम्। ॐ सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं। श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम्। एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं। सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम्। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट्
परम धर्मं परम ज्ञानं त्वां सूर्यं प्रणमाम्यहम्। त्वं देवलोककर्ता च कीर्त्यात्मा करणांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेध सहस्राणि वाजपेय शतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परम दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवे। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिवा जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि
पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्रीसूर्यस्तोत्र। ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहं। बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा कर्णांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति। अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः संभवेः। उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्नाप्तेनैव मन्त्रतः। खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं। नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परम मापो ज्योतिरसोऽमृतं। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अंबिकापतये तुभ्यं उमायाः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तुते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्त महात्मानं सर्वदेहिनां नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि
एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तो प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वहनिं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वहनिं जुहुयात् संयतेन्द्रियः। श्री सूर्यस्तोत्र। ओम सप्ताश्वं समारुह्य ऋणसारथिमुत्तमं श्वेतपदमधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पशङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा कर्णांशकं तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यप्तेजो वायुश्चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनधान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रि सहस्रेषु कृत्वा जागरणं भवेत् यत् फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेध सहस्राणि वाजपेयशतानि च कोटिकन्या प्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा यज्ञेश्वरं देवं तत्फलं समवाप्नुयात् अग्रेश्वर समोपेतो सोमनाथस्तथैव च केदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यनिर्मुक्तः सूर्यलोकं स गच्छति।